ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಹುಣ್ಣಿಮೆಯ ದಿನ ಚಂದ್ರದೇವರು ತಮ್ಮ ಸಂಪೂರ್ಣ ಗಾತ್ರದಲ್ಲಿರುತ್ತಾರೆ. ಅದೇ ರೀತಿ ನಮ್ಮ ಶರೀರವು ಈ ದಿನ ಸಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳನ್ನು ಸ್ವೀಕರಿಸಲು ಸಂಪೂರ್ಣವಾಗಿ ತಯಾರಾಗಿರುತ್ತದೆ. ಇವತ್ತು ಜ್ಯೇಷ್ಠ ಹುಣ್ಣಿಮೆ. ಹುಣ್ಣಿಮೆ ಸಂಪೂರ್ಣತೆ, ಅಪಾರತೆ, ಸಕಾರಾತ್ಮಕ ವಿಚಾರ ಮತ್ತು ಶಕ್ತಿ ಹಾಗೂ ಪೂರ್ಣತೆಯನ್ನು ಪ್ರತಿನಿಧಿಸುತ್ತದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ಚಂದ್ರದೇವರ ಈ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳಿದ್ರೆ ಸರ್ವಗ್ರಹ ದೋಷಗಳು ದೂರವಾಗುತ್ತವೆ, ಎಲ್ಲ ಕೆಲಸದಲ್ಲೂ ಜಯ ಸಿಗುತ್ತದೆ, ಅಪಾರ ಸುಖ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಸಕಾರಾತ್ಮಕ ಬದಲಾವಣೆ ಕಾಣಿಸುತ್ತದೆ. ನಕಾರಾತ್ಮಕ ಯೋಚನೆಗಳು, ಚಿಂತೆ, ಮಾನಸಿಕ ಅಸ್ಥಿರತೆಯನ್ನು ಕೂಡ ಈ ಮಂತ್ರ ದೂರ ಮಾಡುತ್ತದೆ. ಈಗ ಹುಣ್ಣಿಮೆಯ ದಿನ ಏನೇನು ಮಾಡಿದ್ರೆ ಒಳ್ಳೆಯದು ಅಂತ ಹೇಳ್ತೇನೆ, ಆಮೇಲೆ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಹುಣ್ಣಿಮೆಯಂದು ಉಪವಾಸ ಮಾಡಿದ್ರೆ ಶರೀರ ಶುದ್ಧವಾಗುತ್ತದೆ ಮತ್ತು ಮನಸ್ಸಿನಲ್ಲಿ ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ಹೆಚ್ಚುತ್ತದೆ. ಈ ದಿನ ಮಂತ್ರ ಕೇಳಿದ್ರೆ ಅಥವಾ ಜಪಿಸಿದ್ರೆ ತುಂಬಾ ಹೆಚ್ಚು ಫಲ ಸಿಗ್ತದೆ ಮತ್ತು ತುಂಬಾ ಬೇಗ ಫಲ ಸಿಗ್ತದೆ. ಹುಣ್ಣಿಮೆಯ ದಿನ ದಾನ ಕೊಟ್ರೆ ದೇವರ ವಿಶೇಷ ಕೃಪೆ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಪುಣ್ಯ ಫಲವೂ ದೊರೆಯುತ್ತದೆ. ಈ ದಿನ ತೀರ್ಥ ಸ್ನಾನ ಮಾಡಿದ್ರೆ ದೇವರ ಆಶೀರ್ವಾದದ ಜೊತೆ ಶಾರೀರಿಕ ಹಾಗೂ ಮಾನಸಿಕ ಶುದ್ಧಿಯೂ ಆಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಕೋಲಾಪುರ ಮಹಾಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ. ಅಂಬಾಬಾಯಿ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಪೂರ್ಣಿಮಾ ಜಗದೀಶ. ಪೂರ್ಣಿಮಾ ಜಗದೀಶ ಅವರೇ, ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು 3 ಹೊತ್ತು ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ. ಹುಣ್ಣಿಮೆಯಂದು ಯಾವ ಗ್ರಹಣ ಬರುತ್ತದೆ? ಎ. ಚಂದ್ರಗ್ರಹಣ, ಬಿ. ಸೂರ್ಯಗ್ರಹಣ, ಸಿ. ಕೇತುಗ್ರಹಣ, ಡಿ. ರಾಹುಗ್ರಹಣ. ಡಿ. ರಾಹುಗ್ರಹಣ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಜ್ಯೇಷ್ಠ ಅಮಾವಾಸ್ಯೆ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಚಂದ್ರದೇವಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ, ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ ಧ್ಯಾಯತಾಂ ಸರ್ವದೋಷಗ್ನಂ ನಮಾಮೀಂದು ಮುಹುರ್ಮುಹುಃ ಸರ್ವಾನ್ ನರಸಹೇತುಂ ತಂ ನಮಾಮಿ ಸಿಂಧುನಂದನಂ. ರಾಕೇಶಂ ತಾರಕೇಶಂ ಚ ರೋಹಿಣಿ ಪ್ರಿಯ ಸುಂದರಂ
ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम्
ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं
ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम्
ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम्
ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नं नमामीन्दुमुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम्
ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामीन्दु मुहुर्मुहुः सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं